Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature and especially because it is spoken by the Supreme Personality of Godhead. Text 5. Bharatamrita sarvaswam Vishnu vakratad vinishritam Gita gandokam pitva punarjanmana vidyate. By drinking the Ganges water of Gita, the divine quickness essence of Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take birth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Text 6. Sarvopanishado gavo dogda gopalanandanah partho vatsat sudhir bhokta dugdam gitamritam mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf. The beautiful nectar of Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of that milk. Text 7. Ekam shastram devaki putra geetam eko devo devaki putra eva eko mantrastasya namani yani karmapi ekam tasya devasya seva. There need not be one holy scripture. there need be only one holy scripture. Mataji, can you just scroll? Not clear? Yes, Mataji. Mataji, just scroll. Not clear. Yeah, there need be only one holy scripture, the divine Gita, sung by Lord Krishna, Sri Krishna. Only one worshipable Lord, Lord Sri Krishna. Only one mantra, his holy names. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, devotional service unto that supreme worshipable Lord, Sri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Mataji. Hare Krishna, Mataji. Thank you so much. We request all the participants to rename accordingly. The reciters who have got selected for this particular Bhima Ekadashi recitation include the chapter number in your name. Keep your hands raised for easier communication. In our humble obeisances and gratitude to Shri Radha Govinda, Gauravataya and Srila Prabhupada, all the Acharyas in this epic succession. We will start with the chapter 1. Hare Krishna, Mataji. Hare Krishna, Mataji. Can I start, Mataji? Please. Om Namo Bhagavate Vasudevaya. Om Shri Paramatmane Namaha. Atah Prathamodhyayah Arjuna Vishada Yoga Dhritarashtra Uvacha Dharma Kshetre Kurukshetre Samaveta Yuyutsavaha Mamakah Pandavaschaiva Kimakurvata Sanjaya Uvacha Drishtva tu Pandavanekam Vyudham Duryodhanastada Acharyamupasangamya Raja Vachanam Abravit Pashetam Panduputranam Acharya Mahatim Chamom Vyudham Drupada Putrena Tava Shishyena Dhimata Atra Sura Maheshwasa Bhimarjuna Samayudhi Yuyudhano Viratascha Drupadascha Maharatha Drishtaketu Shekitanah Kashirajasya Viryavan Purujit Kunti Bhojascha Saivascha Narapungavaha Yudhamanyusha Vikranta Uttamojasya Viryavan Saubhadro Draupadeyascha Sarva eva Maharathaha Asmakam tu Visishtaye Tannibodha Vijotama Nayaka mama sainasya samnyartham tan ravimite bhavan bhismascha
कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणा सर्वे युद्धा विशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं पर्याप्तं तद्मेताशां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धा पितामहः सिंहनादं विनोद्योच्चैः शङ्खं दद्मौ प्रतापवन् ततः शङ्खश्च भीर्यश्च पनवानकगोमुखाः सहसैवश्च हन्यन्त शशब्दश्च तुमुलोऽभवत् ततः श्वेतैर्हयर्युक्ते महती चिन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदत्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकौ कास्यश्च परमेश्वासः शिखण्डिश्च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खं दद्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अतः व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावानेतां निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यं यस्मिन् रणसमुद्यमे योत्स्यमानान् वीक्षेऽहं यायेतेऽत्र समागताः धार्तराष्ट्राश्च दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणा प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरुनिति तत्र पश्ये स्थितान् पार्थः पित्रानथ पितामहान् आचार्यान् मातुलान् भ्रात्रान् पुत्रान् पौत्रान् सखींस्ततः श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विसिदन्नेदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णं युयुत्सुं समुपस्थितं सीदान्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं शंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तैमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पौत्रस्तथैव च पितामहः मातुलः श्वशुरः पौत्रः शालाः सम्बन्धिनस्तथा एतान्नाहन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतुः किं नो मही कृते निहत्य धार्तराष्ट्रान् का प्रीतिः स जनार्दन पापमेव श्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स्वजनं हि कथं हत्वा सुखिनः श्याम माधव
यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं नाज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षय कृतं दोषं पापस्याभिः जनार्दन कुलक्षय प्रणश्यन्ति कुलधर्म सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रद्यूषन्ति कुलश्रियः स्त्रीषु दृष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानं कुलक्षय च पतन्ति पितरो हेषां लुप्तपिण्डो दक्रियः दोषैरेतैः कुलज्ञानं वर्णसङ्करकराकैः उत्साद्यन्ते जातिधर्म कुलधर्मश्च शाश्वतः उत्साना कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यावसिता व्ययम् यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा जनर्शङ्खे रथोपास्ता उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगं शास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हेलो हेलो हाँ हेलो Yes, Mataji. हरे कृष्णा माता जी हरे कृष्णा शुरू करूं Yes, Mataji, please. ओम श्री परमात्मने नमः अथ द्वितीयोऽध्याय सांख्ययोगः संजय उवाच तं तथा कृपयाविष्टो अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्ष्यमपीह लोके हत्वार्थकामां तु गुरूनिगैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विक्म कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषाम तेव स्थिता प्रमुखे दार्धराष्ट्राः कार्पण्यदोषोपगत स्वभाव पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयसान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमितं वचः
श्रीभगवानुवाच अशोच्यान्वशोचस्त्वं प्रज्ञावादां च भाससे गतासून गतांसु च नानुशोचन्ति पंडिताः न ते वाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्याम सर्वे वयमतः परम् देहिनोऽस्मिन् देहे कौमारं यौवनं जरा तथा देहान्तर्प्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्या तां ततीक्षिस्व भारत यं हि न व्यतयन्त्येते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्त त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्यस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूय अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे एदा विनाशिनं नित्यं येनमजमव्ययं कथं स पुरुष पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय न वानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदागोऽयम् अक्लेद्यो शोषयेव च नित्य सर्वगतस्थाणु अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अत चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकल्पितुमर्हसि धर्म्यादि युद्धाच्छेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि तत स्वधर्मं कीर्ति च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य चा कीर्ति मरणादतिरिच्यते भयाद्राणादुपरतम् मत्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवां च वादां च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखं तरं नु किम्
ओम चले कंटिन्यू। Jyoti Makar Mataji. Yes, Chale. Mataji, Hare Krishna. Sorry, there was a problem with the internet. Fine. So, I'll continue. I'll continue. Oh, 2.37. I 2.37, no? Thank you, Lalita Kannan Mataji. Jyoti Mataji, you may please continue. 37. From 2.37 or 36? 37 Mataji. Okay. हतो वा प्राप्स्यस्ति स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चया सुख दुःखे समे कृत्वा लाभालाभो जया जयो ततो युद्धायुजस्य स्व नैवं पापं वाप्स्यति एषा ते अभिहिता सांख्ये बुद्धि योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ करं बन्धं प्रहास्यसि नेहा अभिक्रम नाशो अस्ति प्रत्यावायो न विद्यते स्वल्पम अस्य धर्मस्य त्रायते महतो भयात् व्यवस्यात्मिका बुद्धिर एके हि कुरु नंदना बहुशाखाह्यानन्ताश्च बुद्ध्यो अव्यस्या नाम यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चिता विदार्ता पार्थ नान्दस्य तिथिवादिना कामात्माना स्वर्गपरा जन्म कर्म फल प्रदां क्रिया विशेष बहुलां भोगेश्वर्य गतिं प्रति भोगेश्वर्य प्रसक्तानां तया प्रहत चेतसां व्यवस्यात्मिका बुद्धि समाधो न विधीयते त्रिगुण्य विषया वेदा निस्त्रिगुण्यो भवार्जुन निद्रिन्दो नित्यस्तत्स्थो निर्योगक्षेम आत्मवान् यावानर्थ उद्पाने सर्वतः सम्पुल्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानत कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फल हेतु भूर्भुमा ते संज्ञोस्तव कर्माणि योगस्त कुरु कर्माणि संगम त्यक्त्वा धनंजय सिद्ध्य सिद्ध्यो समो भूत्वा समत्व योग उच्यते दुरेन ह्यावरम करम बुद्धि योगाध्वनंजय बुद्धो शरणम अम्बिच कृपाण फल हेतवा बुद्धि युक्तो जहाति ही उभे सुकृत दुष्कृते तस्मादोगाय युजस्य योग कर्मसु कौशलम् कर्मञ्च बुद्धि युक्ता ही फलं त्यक्ता मनीषिणा जन्म बंधव इनिर्मुक्ता पदम गच्छन्ति अनायम् यदा ते मोह कलीलं बुद्धि व्यतीतरिष्यति तदा गन्तासि निर्वेदं श्रोतवस्य श्रुतुश्च च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वाप्स्यसि स्थित प्रज्ञस्य का भाषा समाधिस्थ केशवा स्थितगी किं प्रभाषेत किमासीत् व्रजेत किमा प्रजहाति यदा कर्मान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्ट स्थित प्रज्ञस्त दोच्यते
दुखेषु अनुविघ्ना मनः सुखेषु विगता स्पृहा वितारागा भया क्रोधा स्थिता धीर्मुनि उच्यते या सर्वत्र नभिस्नेहास् तत्तत् प्राप्य शुभाशुभं नाभिनादि नाद्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा सहर्ति चायं कुर्माणि सर्वशः इन्द्रियाणि इन्द्रियार्थे भस्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोपस्य परं दृष्ट्वा निर्वर्तते यततो हि अपि कौन्तेय पुरुषया विपाचिता इन्द्रियाणि परमार्थीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्ता असिता मत्परा वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषया अनुपुंस संगास्ते शुष्जायते संगात संजायते कामात् क्रोधो अभिजायते क्रोधाद्वती सम्मोहा सम्मोहात् स्मृति विभ्रम स्मृति भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति राग द्वेष विमुक्तेस्तु विषयानिन्द्रियेषणा आत्म वश्ये विधेयात्मा प्रसादं दिगच्छति प्रसादे सर्व दुःखानां हानिरस्योपजायते प्रसन्नचेतसो याशु बुद्धि पर्यवतिष्ठे नास्ति बुद्धि युक्तस्य नाचायुक्तस्य भावना नाचा भव्यत् शान्तिर् शान्तस्य कुत्सुखम् इन्द्रियाणां हि चरतानां यन्मनो अनुविद्यते तदस्य हरति प्रज्ञां वायुन् आविमा भवसि तस्माद् यस्य महाभावो निगृहीतानि सर्वसा इन्द्रियाणि अर्थेभ्यास् तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्य जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्यम् अनम् अचला प्रतिष्ठं समुद्रम् अपा प्रविशान्ति यद्वात् तद्वत् कामायं प्रविशान्ति सर्वे सा अशान्तिम् अपनोति न कामाकामी विहाय कामान्य सर्वान् पुमहं शर्ति निष्परः निर्मामो निरहंकारा स शान्तिम् अधिगच्छति एषा ब्रह्मी स्थिति पार्था नैनं प्राप्य विमुह्यति स्थितिव्यस्यम् अंतकालेपि ब्रह्मा निर्वाणं रक्षति। हरे कृष्णा। अगर कोई त्रुटि हुई हो तो क्षमा याचना करती हूँ। दंडवत प्रणाम। हरे कृष्ण माताजी। ओम तत्सदिति श्रीमद् भगवद गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण संवादे शांकयोगो नामाभिधीयोऽध्यायः। हरे कृष्ण कृष्ण राम हरे राम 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 हरे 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 राम हरे राम हरे राम हरे राम राम हरे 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 कृष्ण माताजी। ओम हरे कृष्ण माताजी। एक दो माताजी। यस माताजी। ओम श्री कृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः।
अर्जुन उवाच ध्यायसि कर्मणस्ते मदा बुद्धिर्जनार्दन किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेहं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् जीवितानिष्ठा पुरा प्रोक्ता मया नः ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न स सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कच्चित् जादुदिष्टस्य कर्म कृते कार्यते ह्यवसः कर्म प्रकृतिर्जैर्गुणैः कर्मण्येन्द्राणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते यस्त्विन्द्रियाणि मनसा नियम्य रपतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् आसक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्राभिचन्ते न प्रसिद्धयेत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म औदेय मुक्तः संगः समाचर सगयज्ञा प्रजा सृष्ट्वा प्रोवास प्रजापतिः अनेन प्रसवित्यस्त्वं येषो वोदिष्ट कामदुःख देवान् भावयदानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः प्रवरपमाप्स्यता इष्टान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्तत्ताव न प्रदायैभ्यो भुङ्क्ते सेन एव च यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकल्पिसैः भुञ्जते देत्वकं पाप ये पसन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवृत्तिं च सक्रं नानुवर्तन्त्यधीरयः अवायुरिन्द्रियाणामो मोघं पार्थ स जीवति यत्त्वात्मरतिरेवं स्यात्तात्मतृप्तं च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न सास्य सर्वभूतेषु कच्चिदर्थव्यपाश्रयः तस्मात् असक्त सततं कार्यं कर्म समाचर असक्तो यासरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनगादयः लोकसङ्क्रगमेवापि सम्पश्यन् कर्तुमर्हसि यत्यदा सरति श्रेष्ठः तत्तदेवातरो जनः निसयत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्यमवाप्तव्यं वर्त एव च कर्मणि यदिह्यहं न वर्तेयं साधु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म सेदसां शङ्करस्य च कर्तास्य
मुपहन्यामि मा प्रजाः सक्ता कर्णय विद्वांसो यदा कुर्वन्ति भारत कुर्यात्तांस्तदा सक्तः श्रीगेर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनये तज्ज्ञानं कर्म संज्ञिनां चोषये सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाभागो गुणः कर्म विभागयोगो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणस्कर्मसु तान् कृष्णविदो मन्तान् कृष्णभिन्न विशालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मसेदसा निराशीर्निर्ममो भूत्वा युक्तस्य विगतज्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते देवि कर्मभिः एते तप्यसूयन्तो नानुतिष्ठन्ति मे मदम् सर्वज्ञान विमूढांस तान् विद्धि नष्टान् सेदसः Hare Krishna. Not able to hear. Videos got faster. Just check up. Sadrisham cheshtate स्वस्याः प्रकृतिज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियास्ते रागद्वेषौ व्यवस्थितौ तयो नवशम गच्छेतो हृस्य परिपन्थिनौ श्रेयोन् स्वधर्मो विगुणः परधर्मो स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः श्रीभगवानुवाच कामयेष क्रोधः येषः रजो गुण समुद् महापाप्मा विद्येन मिह वैरिणं धूमेन हरे कृष्णा धूमेनाव्रियते वह्निर् यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धि रस्याधिष्ठानमुच्यते ये दैविमोदय हयत्येष ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाणि ज्ञातो नियम्बरदर्शभ पाप्मानं प्रजतिहीनं ज्ञान विज्ञान नाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्य परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परस्तस्तु सः एवं बुद्धे परं भूत्वा
संस्तप्यात्मानमात्मनाः जगे शत्रुं महाभागो कामरूपं दुरासतम्। ॐ तस्य श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरि हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे राम राम हरे हरे राम हरे राम हरे राम राम हरे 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 राम ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ चतुर्थो अध्यायः ज्ञान कर्म संन्यास योगः। श्री भगवानुवाच इमं विस्विवस्वते योगं प्रोक्तवानगमव्ययं विवस्वान् मनवे प्राग मनोरिष्वागवे अब्रवीत्। एवं परम्परा प्राप्तम् इमं राजस्य यो विदुः सकाले नेग महता योगो नष्ट परन्तप स एवायं मया ते अद्य योग प्रोक्त पुरातनः। भक्तोऽसि मे सखाश्चेति रहस्यं हेदतुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे विदितानि जन्मानि दवसार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप। अजो अपि सन्नव्ययात्मा भूतानामीश्वरो अपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय सदुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन। वीतराग भयक्रोधा मन्मया माम् उपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तान् तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजां चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः। तस्य कर्तारम् अपि मां विद्यकर्तारम् अव्ययम्। न मां कर्माणि लिप्यन्ते न मे कर्म फले स्पृहा इति मां यो अभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः गुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वधरं कृतं। किं कर्म किमकर्मेति कवयो अप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्मयः पश्येत् कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्त कृष्ण कर्मकृत्। यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानाग्निदग्ध कर्माणं तमाहु पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण् अभिप्रोतो
वृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत सिद्धात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्न आप्नोति किल्बिषं यत्र चालाभसन्तुष्टो द्वन्द्वातीतो विमत्सर समसिद्धावसिद्धौ च कृत्वा विना निपत्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतस यज्ञायाम् आश्रितः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म अविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिनः दैवमेवापरे यज्ञं योगिन पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनि इन्द्रियाणि अन्ये सम्या आग्निषु जुह्वति सप्तादीन् विषया अन्य इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञा योगयज्ञस्तथा परे स्वाध्याय ज्ञान यज्ञा च यतय शंसितव्रताः अपाने जुह्वति प्राणं प्राणे अपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायाम परायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वे अप्येते यज्ञविदो यज्ञशविदः कल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽयज्ञस्य कुतो अन्य कुरु सत्तमः एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञ परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण दृष्ट्यस्यात्मन्यतो मयि अभिचेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञान फलवेनैव दुज्जिनं सन्दरिष्यसि यतैतांसि समिक्तोऽग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सत्कृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्पर संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अशीरेणाधिगच्छति अश्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो असुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्जीन संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं दुष्टं ज्ञानासिमात्मनः सिद्वैनं संशयं योग मादिष्टोदिष्ट भारतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास्य योगो नाम चतुर्थो अध्यायः। हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे।
ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं संससि यश्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्री भगवान् उवाच सन्न्यासकर्मयोगश्च निःश्रेयसकरा उभौ दयोस्तु कर्म सन्न्यास कर्मयोगो विशिष्यते। ज्ञेयस नित्य सन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुगम बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते बलं यत्साङ्ख्ये प्राप्यते स्थानं तद्योगैरभिगम्यते। एहं साङ्ख्यं च योगं च य पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। योगयुक्तो मुनिर्ब्रह्म न सिरेणाधिगच्छति योगयुक्तो विसुप्तात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् कच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति तारयन् ब्रह्मण्याताय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन भस्मभद्रमिवाम्पसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिन कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्त कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्त कामकारेण बले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्म फलं संयोगं स्वभावस्तु प्रवर्तते नातत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नासीदमात्मनः देशामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तादात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्रह्मणे कविहस्तिनि सुनिश्चैव सुभागे च पंडिता समदर्शिनः इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजोत्प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शे स्पशक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगायुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न देषु रमते बुधः शक्नोति हैव यसोढुं प्राक्शरीर विमोक्षणात् कामक्रोधात् भवं वेहं सयुक्त सा शुगी नरः योऽन्तशुकोऽन्तर रामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्म निर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्म निर्वाणं
ऋषयः क्षीणकल्मषाः छिन्नद्वैदयतात्मानः सर्वभूतहिते रताः कामक्रोधाभियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुषैवान्तरे भ्रुवोः प्राणपानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमणो बुद्धिः मुनिर्मोक्षपरायणः विगते च भयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते। ओम तत्सस्तिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्ण राम। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्री भगवानुवाच अनाश्रित कर्म फलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्ज्ञैर्न चाक्रियः यं सन्न्यासम् इति प्राहुः योगं तं विद्धि पाण्डव न हि सन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरोक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उदारेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मना प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयोः ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाशमकाञ्चनः सुहृन्मित्रायुदासीन मध्यस्थदेवस्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मनः नात्युच्छ्रितं नातिनीचं चैलाचिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचितेन्द्रियक्रियः उपविश्यासने युञ्जाद् योगम् आत्मविशुद्धये समं कायशिरो ग्रीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः युञ्जन् एवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थाम् अधिगच्छति नात्यश्रनस्तु योगोऽस्ति न चैकान्तम् अनाश्रितः
न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवातिष्ठते निःस्पृह सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवत्तस्तः नीङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगम् आत्मनः यत्रो परमेते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद् बुद्धिग्राह्यम् अतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसञ्जिनितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा संकल्प प्रभवान् कामांस् त्यक्त्वा सर्वान् आशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरामेद् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलम् अस्थिरं ततस्ततो नियम्येतद् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखम् उत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जन् एवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखम् अश्नुते सर्वभूतस्थम् आत्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकम् आस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपमेन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाति बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतथा शक्यो वाप्तुम् उपायतः अर्जुन उवाच आयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कञ्चिन्नोऽभ्यविभ्रष्टशा छिन्नाभ्रम् इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणा पति
एतन्मे संशयं कृष्ण चेतुम् अर्हस्य चेतुम् अर्हस्य श्रेष्ठः त्वधन्य संशयस्यास्य चेता नाहि उपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उष्टित्वा शाश्वतीः समाः शुशीनां श्रीमतां गीहि योगभ्रष्टोऽभिजायते। अथवा योगिनाम् एव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदि दृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन। योगिनाम् अपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तातमो मतः। ओम तत्सत्ते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। ओम हरे श्री हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम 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 हरे हरे राम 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 हरे हरे हरे। कृष्ण हरे हरे कृष्ण माताजी। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अतः ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। श्री भगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयः अन्यज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं दृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न
त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैर् येभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्धार्धी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति सहमात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या नियतां स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तु फलं तेषां भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विद्युर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे हरे कृष्ण हरे कृष्ण राम हरे राम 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 हरे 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 कृष्ण। ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षर ब्रह्म योगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भाव पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु माम् अनुस्मर युध्य च
मय्यर्पितमनो बुद्धि मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अणोरणीयांसम् अनुस्मरेद्य सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः पश्चात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषम् उपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणमास्थितो योगधारणाम् ॐ इत्येकाक्षर ब्रह्मं व्याहरान् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम् अशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनालोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्रागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्रागमे वशः पार्थ प्रभवत्याहरागमे परस्तस्मात् तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यस्तु न विनश्यति अव्यक्तोऽक्षरसित्युक्त तमाहुः परमां गतिं यः प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तःस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभा अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चन्द्रमासं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जहतः शाश्वते मते एकया यात्यन्यवृत्तिम् अन्यया वर्तते पुनः नैते स्मृति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्म योगो नाम अष्टमोऽध्यायः हरिः ओम् श्री गुरुदेव राम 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 हरे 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 कृष्ण। ललिता नारायण माताजी, हरे कृष्ण। हरे कृष्ण शिरीष कार्यक्रम।
Sharda Narayan Mataji, can you recite chapter 9? Yes, sir. You can start, Mataji. Hare Krishna. Hare Krishna Mataji. Ada Om Namo Bhagavate Vasudevaya. Ada Sri Krishna Paramatmane Namaha. Namo-dhyāyaha Raja-vidya Raja-guhya-yogaha Sri Bhagavan Uvacha Idam tude guhyadamam pravechyamanya-suyave Jnanam vijnana-sahidam yajnatva moshase ashubhat Raja-vidya Raja-guhyam pavitram idamuttamam pratyakshapagamam dharmyam susugam gartum-avyayam ashraddhadana purusha dharmasya saparam taba अप्राप्यमां निवर्तन्ते मृत्युस्मरवर्त्मने मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं देशवस्थितः न चामस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृत् न च भूतस्थो ममात्मा भूतभावनः यदाकाशस्थितो नित्यं वायु सर्वत्र घो महान् तदा सर्वाणि भूतानि मस्तानित्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पतो विसृजाम्यहं प्रकृतिं स्वाम् अवाष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृष्णम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबन्धनधीदनज्ञया उदासीनवदासीनम् असक्तं तेषु कर्मसु मायाध्यक्षेण प्रकृति सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढां मानुषीधनुमाश्रितं परं भावम् अजानन्तो मम भूता महेश्वरम् मोघकर्मणो मोघज्ञानाविचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीष्टाः महात्मनास्तु मां पार्थे देवीं प्रकृतिमाश्रिताः भजन्ते अनन्यमनसो ज्ञात्वा भूतादिम् अव्ययम् सततं कीर्तयन्तो मां यदन्तश्चादृढावृतः नमस्यन्त्यश्च मां भक्त्या नित्ययुक्तामुपासते ज्ञानयज्ञेन चाभन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञ स्वात्वाहम् अहमौषधम् मन्त्रोऽहम् अहमेवाज्यम् अहमग्निरहं हुतम् पिताहम् अस्य जगतो माधा धाता पितामहः निवेद्यं पवित्रमोङ्कार ऋक्सामायुजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासा शरणं सुहृत् प्रभव प्रलयस्थान निधानं बीजमव्ययम् तवाम्यह्यम् अहं वर्षं निगृणात् मृदुसृजामि च अमृतं चैव मृत्युश्च सततश्चाहमर्जुना त्रैवेद्यमां सोमवाम्बूदपापा यज्ञेरिष्टा स्वर्गदिवार्तयन्ति ते पुण्यम् आस्वाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गदागदं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जानां परिवासते तेषा नित्यभियुक्तानां योगक्षेमं वहाम्यहम् ये व्यन्यदेवता भक्त्या यजन्ते श्रद्धयानिताः तेऽपि माम् एव कौन्तेय यजन्त्या विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् अभिजानन्ति तत्ते न दश्चवन्दिते याधिदेवावृता देवान् ऋतन्यान्ति वृतावृतः भूतानि यान्ति भूतेज्या यान्ति मध्याजिनो अभिमाम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति
तदहं भक्त्युपहृतम् अश्नामि प्रेतात्मनः यत्करोषि यदश्नासि यत्जुहोषि ददासि यद तत्तपस्यसि कौन्तेय तत्कुरुषामदर्पणम् शुभाशुभावलेरेवं मोक्षस्य कर्मबन्धने हि संन्यास योग युक्तात्मा विमुक्तो माम् उपेक्षसि सम्मोहं सर्वभूतेषु न मेदेषु अस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अभिचेद सुदुराचारो भजते मम नन्यभाक् साधुरेव मन्तव्या सम्यक् व्यवसितो हि सः क्षिप्रं भवद्धि धर्मात्मा शशशान्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्ता प्रणश्यति मां हि पार्था व्यपाश्रित्य एवि सुभावयोनयः स्त्रियो वैश्यास्ततो शूद्रा देवी याति परागति किं पुनः ब्राह्मणा पुण्या भक्ता राजर्षयस्तदा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मत्याजी मां नमस्कुरु माम् एवश्यसि युक्तेवम् आत्मानं मत्परायणः ओम सत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योग नाम नवमोऽध्यायः। हरे हरे राम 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 हरे कृष्ण कृष्ण राम राम हरे हरे राम राम हरे हरे राम हरे राम हरे कृष्ण एवरीवन। ओम श्री परमात्मने नमः। अध्याय चैप्टर 10 विभूति योग। भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदु सुरगना प्रभवं न महर्षय अहमार्दिः देवानां महर्षिणां च सर्वशः। यो मां जमनादिं च वेत्ति लोकमहेश्वरम् अस्वमूढः स मर्त्येषु सर्वपापै प्रमुच्यते। बुद्धिर्ज्ञान सम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च। अहिंसा समता तुष्टिस्तपो दानं यशः भवन्ति भावा भूतानां मत्तेव पृथग्विधा। महर्षिः सप्तपूर्वे चत्वारो मनवस्थता मद्भावा मानसा जाता येषां लोक इमां प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो विकल्पेन योगेन युञ्जते नात्र संशयः। अहं सर्वस्य प्रभुः मत् सर्वप्रवर्तते इति मत्वा भजन्ते मां बहुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयस्तञ्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थ महमज्ञानजं तमः नाशयाम्यात्मभावस्तो ज्ञानदीपेन भास्वता। परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। आहुस्त्वा मुष्यः सर्वे देवर्षि नारदस्तदा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवा। स्वयमेवात्मनात्मनः वेत्तत्वं पुरुषोत्तम भूतभाव न भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान्निस्त्वं व्याप्य तिष्ठसि।
कथम विद्यामहं योगिस्त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्येषु भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मेमृतम् हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्त्यो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामः विष्णुर्ज्योतिर्षां रविरंशुमान् मरीचिर्मतु तास्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवाः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्कराश्चास्मि वित्योषो यक्ष रक्षसां वसूनां पावकश्चास्मि मेरुं शक्राणि माहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानि माहं स्कन्दं सरसामस्मि सागरः महर्षिणां भृगुरहं गिरामस्येकमक्षरं यज्ञानां जपयज्ञस्मि स्थावराणां हिमालयः अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां च चित्ररथः सिद्धानां कपिलो मुनिः उच्चश्रवासमाश्वानां विद्धि मां मृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक प्रजन्नश्चास्मि कन्दर्पः सर्पानामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्याम चास्मि यमसंयमतामहम् प्रह्लादस्मश्चि दैत्यानां कालयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम् पवनाः पवतास्मि रामः शस्त्रभूतामहं झषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गानामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामः अक्षराणामकारोऽस्मि द्वन्द्वसामासिकश्च च अहमेवाक्षयः कालो धाताः विश्वतोमुखः मृत्युः सर्वहरश्चामुद्भवश्च भविष्यतां कीर्तिः श्रीर्वाक् नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहस्तांस्तथा साम्नां गायत्री छन्दसामसहं मासानां मार्गशीर्षो अमृतानां सुकुमारः द्यूतं छलयात मंसि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववताहमहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनिमानप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदमर्जुन न तदस्ति विना यस्यान्मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्विभूतिमस्तस्त्वं श्रीमधुर्जितमेव वाह तत्तदेवावगच्छत्वं मम तेजस्वसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टद्याममिदं कृष्णमेकांशेन स्थितो जगत्
Hare Krishna. If I made any mistakes, please forgive me. Thank you. ओम तत्सदिति श्रीमद् भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। Hare Krishna, Hare Krishna, Krishna Hare Krishna, Hare Hare Hare, Ram Hare Ram Rama, Ram Hare Ram Rama, Rama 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 Rama, Hare Hare Hare. Hare. Hare Krishna Hare Krishna, Hare ओम नमो भगवते वासुदेवाय। श्रीकृष्ण परमात्मने नमः। अथ एकादशोऽध्यायः। विश्वरूपदर्शनयोगः। अर्जुन उवाच मदम् अनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्तयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाभ्ययो हि भूतानां श्रुतो विस्तरशो मया तत्त्वं कमलपत्राक्ष माहात्म्यम् अभिजाव्ययम्। एवमेतद्यथात्तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम। मन्यसे यदि सत्शक्यं मया दृष्टिमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे वार्तरूपाणि शतशोऽध्यासहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहुन दृष्टपूर्वाणि पश्चाश्चाररि भारत। इहैकस्तं जगत्कृष्णं पश्चाथा सचराचरं मम देहे गुणाकेश यच्चान द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव सचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम्। सन्ध्य उवाच एवमुक्ता ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेक दिव्याभरणम् दिव्यनेकादतायुधम् दिव्यमाध्याम्बराधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यामयं देवम् अनद्धं विशदोमुखम्। दिवि सूर्यसहस्रस्य भवेत् युगपतुत्थिता यदि वा सदृशी स्यात् वासस्तस्य महात्मनः। तत्रैकस्तं जगत्कृष्णं प्रविभक्तं अनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तथा। ततसा विस्मयाविष्टो दृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिम् अभाषत। अर्जुन उवाच पश्यामि देवां तव देवदेहे सर्वां सदा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषीन् च सर्वान् उरगाश्च दिव्यान् अनेकबाहोदरभक्तनेत्रं पश्यामि तां सर्वतो अनन्तरूपम्। नान्दां न मध्यं न पुनस्तवादि पश्यामि विश्वेश्वर विश्वरूपा। किरीडनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तम् पश्यामि तां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कादुदिमप्रमेयम्। तामक्षरं परमं वेदितव्यं तवस्य विश्वस्य परनिधानम्। तमव्ययश्चाश्वतधर्मगोप्ता सनातनस्तं पुरुषो मधो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि तां दीप्तहुताशवक्त्रं स्वतेजसा विश्वविधं तबन्धम्। द्याव्यापृथिवोरिदमन्तरं हि व्याप्तं द्वयेकेन दिशश्च सर्वः दृष्टाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मान्। अमीहि त्वां सुरसङ्गा विशन्ति केचित् भीत्वा प्राज्ञलयो गृह्णन्ति स्वस्तित्युक्ता महर्षि सिद्धसङ्घा स्तुवन्ति तं स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो यथा साध्या विश्वशिनो मरुतजोष्मसपाश्चां गन्धर्वयक्षासुरसिद्धसङ्घा विशन्ति तां विस्मिताश्चैव सर्वे। रूपं महद्बहु भक्तनेत्रं महाबाहो बहु बाहुरूपपादं बहुदूरं बहुद्रष्टाकराळं दृष्ट्वा लोका प्रविदित्यास्तदाहं नभस्पृशं दीप्तमनेकवर्णं
यत्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि तां प्रविदितान्तरात्मा धृतेन विद्धामि शमं च विष्णो द्रष्टाकराळानि च ते मुखानि दृष्टैव कलानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमीजतां धृतराष्ट्रस्य पुत्रा सर्वे सहैवावनिभालसङ्घै भीष्मो द्रोणसूदपुत्रस्तदस्सो सहाय समधियैरभियोधमुख्यै वक्त्राणि ते त्वरमणा विशन्ति द्रष्टाकराळानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्द्रेशते चूर्णितेरुत्तमाङ्गै यथा नदीनां बहवो भुवेगा समुद्रमेवाभिमुखा द्रवन्ति तदा तवामि नरलोकवीरा विशन्ति वक्त्राणभिज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तदेव नाशाय विशन्ति लोका तवापि वक्त्राणि समृद्धवेगा लेलीहसे गृहमानस्तमन्दात् लोकान् समग्रान् वदने ज्वलद्भिः तेजाभिराभूर जगत्समग्रं वासस्तवोग्रा प्रतिपत्ति विष्णो आख्याहि गोमा भवानुग्ररूपो नमोऽस्तु देतो देववर प्रसीदा विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्ति श्रीभगवानुवाच कालोऽस्मि लोकाक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः त्रिदेवि त्वां न भविष्यन्ति सर्वे यो अवस्थिता प्रत्यनिकेषु योधः तस्मात्त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून्मुक्षराज्यं समृद्धं मय्येवेदनिहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं ददानान्यवियोधवीरान् मया हतस्त्वं जहिमा प्रतिष्ठा योद्धस्य जेधातिरणे सवत्मान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताज्ञनिर्वेपमानः किरीटी नमस्कृत्वा भूयमेवाह कृष्णं सगद्गदं वेद प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रहिष्याद निरञ्जते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गः कस्मादेना न मेरन्महात्मन् गरीयसे ब्रह्मणभ्याधिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं तत्तत्परं यत् त्वमादिदेवा पुरुषः पुराण तमस्य विश्वस्य परनिधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणश्च शाङ्गः प्रजापतिस्तं प्रपितामहश्च नमो नमस्ते तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वदैव सर्वः अनद्धवीर्यामृतविक्रमस्तं सर्वं समाप्नोषि तदोषि सर्वः सखेति मत्वा प्रसवं यदुक्तं हे कृष्णा हे यादवा हे सखेति अजानदामहि मानं दवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासातमसत्कृदोषि विहारशय्यासन भोजनेषु एकोऽधव्याभ्याच्युत तत्समक्षं तत्समायेत्तमहमप्रमेयं पिदासि लोकस्य चराचरस्य तमस्य भुजश्च गुरोर्गरीयात् न त्वस्तमोऽस्याभिधिकुतोऽन्यो लोकत्रयोऽभ्यावृतिमप्रभाव तस्मा प्रणम्या प्रणिधाय कायं प्रसादेया त्वामहमीशमीड्यं पितेव पुत्रस्य सगवे सगो प्रिया प्रियार्हासि देव सोढुम् अदृष्टपूर्वं वृषितोऽस्मि दृष्ट्वा भयेन च प्रविदितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटनं गदिनं चक्रहस्तम् इच्छामि तं द्रष्टुमहं तदैव तेनेव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच
मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्दमाद्यं यत्मे तदन्येन न दृष्टपूर्वं न वेदयज्ञादयनेत् न दानेत् न जाक्रियाभिर्न तपोभिरुग्रै एवं रूपं शक्य अहं त्रिलोके द्रष्टुं तदन्येन गुरु प्रवीरा मा देवदा मा च विमूढभावो दृष्ट्वा रूपं घोर इदक्ममेधं वेदी विप्रीतमना पुनस्तां तदेव मे रूपमिद प्रपश्य सञ्जय उवाच इत्यार्जुनं वासुदेवस्तदोक्त्या स्वगं रूपं दर्शयामास भूया आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यवभूत् महात्मा अर्जुन उवाच दृष्टमेदं मानुषारूपं तव सौम्यं जनार्दन इदानीं अस्मि संवृत्ता तथेदं प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शम् इदं रूपं दृष्टवानसि यत् मम देवावप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदे स तपसा न दानेन न तेजया शक्यमेवं विदो दृष्टं दृष्टवानसि मां यथा भक्त्या अनन्यया शक्य अहमेवं विदो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परं तप मत्कर्मा कृत्तत्परमो मदभक्ता संगवर्जिता निर्वैरा सर्वभूतेषु यथा मामेति पाण्डव ओम सत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योग नाम एकादशोऽध्यायः हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे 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 कृष्ण हरे हरे राम। Hare Krishna Mataji, please. ओम श्री परमात्मने नमः। अथो भक्ति योगो नामो द्वादशो अध्याय। अर्जुन उवाच एवं सततो उक्ताये भक्तास्तं परि उपासते ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमाः। श्री भगवान् उवाच मया विश्व मनोजेमं नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः ये तक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमोचलं ध्रुवं संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतो हिते रताः क्लेशोऽधिकतरोस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्तो उपासते तेषामहं समुद्धर्ता मृत्यु संसार सागरात् भवामि न चिरात् पार्थो मया वेशितो चेतसम् मय्येव मौन आधत्स मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतो ऊर्ध्वं न संशयः अथो चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छप्तुं धनञ्जय अभ्यासेऽपि असमर्थोऽसि मत्कर्मो परमो भव मदर्थम् ओपि कर्माणि कुर्वं सिद्धिमवाप्स्यसि अथ इतदोपि अशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततो कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागो त्यागात् शान्ति अनन्तरम् अध्येष्टा सर्वभूतानां मैत्रो करुणो एव च निर्ममो निरहङ्कारः समदुःखो सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितो मनो बुद्धिः
जो मद्भक्तो स मे प्रियो। जस्मात् न उद्बीजते लोको लोकात् न उद्बीजते चौज। हर्षामर्षो भयोद्वेगै मुक्तो ज स च मे प्रिय। अनपेक्षो शुचिर्दक्षो उदासीनो गतो व्यथः सर्वारंभ परित्यागी जो मद्भक्तो स मे प्रियः। जो न हृष्योति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भुक्तिमान् च स मे प्रियः। समो शत्रौ च मित्रे च तथा मान अपमानय शीतोष्णो सुख दुःखेषु समो संगो विवर्जितः। तुल्यो निंदा स्तुतिर्मौनी संतुष्टो जेन केनचित् अनिकेतो स्थिरमोति भुक्तिमान् मे प्रियो नरः। ये तु धर्मामृतो मीदं यथोक्तं पौरि उपासते श्रद्धो धानमत्परमा भक्तास्ते अतीव मे प्रियाः। ओम तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नामो द्वादश अध्यायो। श्री कृष्णाय हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे राम राम हरे हरे। हरे हरे राम राम हरे। ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्र क्षेत्रज्ञ विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्र क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम ततक्षेत्रै च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। इच्छा द्वेष सुखं दुःखं संघातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधिः दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चान्यन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञार्थार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यतत् प्रवक्ष्यामि यज्ञानत्वामृतमश्नुते अनादिमत्परं ब्रह्म न सदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिस्मल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च
बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्ममत्वात्मतद्विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृच्च तज्ज्ञेयं रसष्णु प्रभविष्णु च ज्योतिषामपि च तज्ज्योतिः तमसः परमुच्यते ज्ञानं नेयं ज्ञानगम्यं हृदि सर्वस्य तिष्ठतम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारांश्च गुणाश्चैव विद्धि प्रकृति संभवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थितो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसंयोगस्य सदसद्यो निजं जन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमामेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेमवजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चान्ति तरन्त्येव मृत्युं श्रुतिपरायणाः यावत् संजायते किंचित् तत्सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञयो संयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथक् भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं लोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अनन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र विभागयोगो नाम त्रयोदशोऽध्यायः। हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण
श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यममागता सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता। सत्त्वं रजस्तम् इति गुणाः प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन च नघ। रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम्। तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्त्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां शमस्पृहा। रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्। तदोत्तम विदां लोकान् अमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम्। रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वात् संजायते ज्ञानम् रजसो लोभ एव च। प्रमादमोहौ तमसो भवतो ज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा। जगन्निगूढवृत्तिस्था अधो गच्छन्ति तामसा। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणान् एतान् अतीत्य त्रीन् देहि देहसमुद्भवान्। जन्म मृत्यु जरा दुःख विमुक्तो मृतमश्नुते। श्री अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणामेतान् अतीतो भवति प्रभो। किमाचार कथयिष्यतां स्त्रीन् गुणान् अतिवर्तते। श्री भगवान उवाच
प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डवः न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणेभ्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समः दुःख सुख स्वस्थ समलोष्टाश्मकाञ्चनः तुल्य प्रिया प्रियो धीरस्तुल्य निन्दात्मसंस्तुतिः मानापमानयो तुल्य तुल्यो मित्रारिपक्षयो सर्वारंभ परित्यागी गुणातीतः स उच्यते माञ्चयो व्यभिचारेण भक्ति योगेन सेवते स गुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाम् अमृतस्य व्यवस्य च शाश्वतस्य च धर्मस्य सुखस्य एकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्याय हरे कृष्णा हरे हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे हरे राम हरे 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 उत्तरायण हरे हरे राम राम हरे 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 राम कृष्ण कृष्ण हरे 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 कृष्णा सबको दंडवत प्रणाम। अथ पंचदशोऽध्याय पुरुषोत्तम योग। श्री भगवानुवाच ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं बाहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसिता तस्य शाखा गुणः प्रविद्या विषय प्रवाद अधश्च मूलानि सन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्य तथोपलभ्यते नान्तो न चादिं च सम्प्रतिष्ठा अश्वत्थमेनं सुदृढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता नानिवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः वृत्ति प्रशिता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वविमुक्ता सुखदुःखसङ्गे गच्छन्ति मूढा पदमव्ययं तत् न तद्भासते सूर्यो न शशाङ्को न पावका यत् गत्वा न निवर्तन्ते तद्धाम मम ममेवांशो जीवलोके जीवभूत सनातन मम षष्ठानीन्द्रियाणि प्रकृतिस्थानि पश्यति शरीरं यत् आप्नोति यच्चाप्युत्क्रमामतीश्वर धृत्वा एतानि संयाति वायुर्गन्धानि विषया श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुसेवते उत्क्रामन्तस्थितं वापि गुञ्जानां वाग्नावितं मूढानां पश्यन्ति पश्यन्ति ज्ञानचक्षुषा यत्तन्तो योगिनश्चैनं पश्यन्ति आत्मनि अवस्थितं यत्तन्तो अकृतात्मानो नैनं पश्यन्ति चेतसः यत् आदित्यगतं तेजो जगत् भासते अखिल यत् चन्द्रमसि यत् अग्नौ तत्तेजो विधिनामकाम् गामाविषय च भूतानि धारयामि अहमोजसा उष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहाश्रितः प्राणपानसमायुक्तः पचामि अन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानपोहनं च वेदस्य सर्वे अहमेव वेद्यो वेदान् विद्वेद विदेव चाहम्
द्वाविमौ पुरुषो लोके क्षराक्षर एव च सर्वाणि भूतानि कूटस्थो अक्षरः उच्यते उत्तमः पुरुषः तु वन्य परमात्मेति उदाहृतः यो लोकत्रयमाविश्य विभक्ति अव्यहीश्वरः यस्माक्षरम् अतीतोऽहम् अक्षरात् अपि च उक्तम् अतोऽस्मि लोके वेदे च प्रतित् पुरुषोत्तमम् यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविदित् भजति मां सर्वभावेन भारत इति गुह्यतं शास्त्रम् इदम् उक्तं मया नघ एतत् बुद्ध्वा बुद्धिमानस्य विकृतश्च भारत। ओम तत्सदिति श्रीमद्भागवत गीतासु उपनिषत्सु ब्रह्म विद्यायां योगे शास्त्रे श्री कृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे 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 हरे। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुर संपद् विभाग योगः। श्री भगवान् उवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोग व्यवस्थितिः दानं तमश्च यज्ञश्च साध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दया भूतेष्वलोलुप्त्वं मार्धवं ह्रीरचापलम् तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्भोऽभिमानस्य क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरी मता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरस्य प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमधान्विताः मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशसतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः अनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि पुण्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु शुचौ आत्मसंभावितास्तब्धा धनमानमतान्विताः यजन्ते नाम यज्ञस्ते दम्भेना विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु पद्विषं तोभ्यसूयकाः तानहं द्विजतः क्रूरान् संसारेषु नराधमान् क्षिपां यजस्रम् अशुभान् असुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येथं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैः त्रिभिर्नरः अचरात्यात्मनः श्रेयः ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम्
तस्मात् शास्त्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ ज्ञात्वा शास्त्र विधानोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर सम्पद् विभाग योगो नाम षोडशोऽध्यायः। हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे राम हरे हरे हरि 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 राम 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 हरि बोल हरि बोल हरे राम हरे हरे राम हरे राम राम राम। हरे ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तानि विद्यासुरनिश्चयान्। आहारास्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विकप्रियाः कट्वं ललवनात्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयः प्रदाः। यातयामं यतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यस्तव्यमे वेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवं ब्रह्मचर्यामहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चेत् साध्वायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाकृतं। दातव्यमिति यद्दानं दीयतेनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाकृतम्। ओम तत्सदिति निर्देशो ब्रह्मणः त्रिविधः स्मृतः
ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादो मित्युक्ताः कृत्या यज्ञदानातपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनं तदित्यभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव तदर्थेयं सदित्येवाभिधीयते अश्रद्धया कृतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो यथा ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे राम हरे राम राम हरे हरे राम हरे राम राम। हरे कृष्ण माता जी। Yes, Mataji. हरे कृष्ण माता जी। हरे कृष्ण माता जी। ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्ष संन्यास योगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्म फलत्यागं प्राहुस्ताभ्यं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म न त्याज्यमिति चापरे। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानि मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यथा त्यागीनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तदा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवां चैवात्र सम्पञ्चमम्। शरीरवाग्मिनोभिर्यत् कर्म प्रारभेत् नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्य कृतबुद्धित्वां न स पश्यति दुर्मति। यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते हत्तापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति
त्रिविधः कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु तज्ज्ञानं यज्ञानं नानाभावान् पृथग्विदान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यत्तु कृत्स्नवदे कस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतकृतम् अपलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसान् अनवेक्ष्य च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागे कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तप्राकृतस्तब्धा शठो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं वृतेश्चैव गुणत्रस्तिविधं शृणु रोच्यमानमशेषेण पृथग्भेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयदावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तामसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु सर्वकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चन्ति मेधा धृतिः सा पार्थ तामसी सुखं त्रिदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहानमात्मनः निद्रालस्य प्रमादोऽर्थं तत्तामसमुदाहृतं न दतस्ति पृथिव्यां वा दिवि देवेषु नापुत्वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यथेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियाविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपः शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमासिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वभावजं कृषिगौराक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यदा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यस्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्
सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धि परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यदा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धिविशुद्धया युक्तः धृत्यात्मानः नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्यजस्य च विविक्तसेवी लघ्वासी यतवाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्यते निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचयति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्वपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अधचेत् त्वमहङ्कारात् न श्रोष्यसि निविवक्ष्यसि यदहङ्कारमाश्रित्य नयोत्स्य इति मन्यसे विद्वेष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्ववसोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ स्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमुश्रैदेशेषेण यदेच्छसि तदा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मद्याजी मां नमत्कुरुः मामे वैश्यसि अत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नापतस्ताय नाभक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अद्वेष्यते च य इमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावानसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तशुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं श्रौषम् अद्भुतं रोमहर्षणं व्यासा प्रसादाच्युतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजं संस्मृत्य संवादम् इममद्भुतं केशवार्जुनयो पुण्यं
दृश्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमद्यद्भुतं हरेः विस्मयो मे महान् राजन् दृश्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णः यत्र पादो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे राम हरे राम कृष्ण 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 हरे राम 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 हरे हरे राम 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 हरे हरे राम राम हरे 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 राम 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 हरे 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 कृष्ण राम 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 हरे हरे Hare Krishna. Hare Krishna, everyone. Host, you can hear me? Yes. Now Mr. Prabhu is a bit outside. So it's very nice on Ekadashi, Baimi Ekadashi or Jaya Ekadashi this is called. So you have chanted very nicely all the shlokas. So just on this auspicious day, you can do some auspicious thing, that's donating something for temple construction. And almost the Annadan hall is getting ready and Brahmachari cottage is almost ready now. So just I'll show a video where you can see what is the structure going on now. And